ओम श्री परमात्मने नमः अद प्रथमोऽध्यायः अर्जुन विषाद योगः धृतराष्ट्रो वाच धर्मक्षेत्रे कुरुक्षेत्रे समवेताय युत्सवः नाम काः पाण्डवाश्चैव किमकुर्वत संजय संजयोवाच दृष्ट्वा तु पाण्डवानीकम् व्यूटं दुर्योधनस्तथा आचार्यमुपसंगम्य राजावचनमब्रवीत् पश्येता पाण्डुपुत्राणाम् आचार्यमहतीं चमुं व्यूटं द्रुपदपुत्रेण तव शिष्येन धीमत अत्र शूरा महेश्वासा भीमार्जुनसमायुति ययुधानो विराडश्च ध्रुपदश्च महारथः दृष्टकेतुश्चैकितानः काशीराजश्च वीर्यवान् पुरिदित्कुन्दिभोजश्च शैभ्यश्च नरपुङ्गवा युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वहेव महारथः दृष्टके अस्माकं तु विशिष्टाये स्थानिबोधद्विजोत्तमा नायका मम सैन्यस्य सम्यार्थं तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामाविकर्णश्च सौमदत्तिर्जयद्रथा अङ्गे च बह्वशूरा मतिर्त्ये त्यक्तजीवित नानाशस्त्रप्रहरणा सर्वे युद्धविशारत अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तदमे देशां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा पाकमवस्थितः भीष्ममेवापि रक्षन्तु भवन्तः सर्वहेव हि तस्य संजयनन्नर्षम् गुरुवृद्धपितामह सिंहनादं विनद्योचै शङ्खं दत्मो प्रदा भवान् ततः शङ्खाश्च भैर्यश्च पणवानगोमुख सहसेवाप्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततश्वेतैर्हयैर्युक्ते महतिश्चन्दने स्थितौ मातपः पाण्डवश्चैव दिव्यो शङ्को प्रदध्मतु पाञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पौण्ड्रं दत्मो महाशङ्कं भीमकर्मावृको अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सकदेवश्च सुकोशमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराडश्च शात्रिकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते सौभद्रश्च महाबाहु शङ्गान्दत्मक् पृथक् पृथक् शहोशोदात्तराष्ट्राणां हृदयानीव तारयत् नभश्च पृथिवीं चैव तुमलो व्यनुनातयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपित्वजः प्रवृद्धे शस्त्रसंपादे धनुरुद्यम्य पाण्डवः अर्जुन उवाच सेन